అందరికీ నమస్సుమాంజలులు. స్తోత్ర కథనమునకు స్వాగతము. శ్రీరామ సహస్రనామ స్తోత్రము. శ్రీరామాయ నమః. అస్య శ్రీరామ సహస్రనామ స్తోత్ర మహామంత్రస్య భగవాన్ ఈశ్వర ఋషిః అనుష్టుప్ ఛందః. శ్రీరామః పరమాత్మా దేవత శ్రీమన్మహావిష్ణుర్ ఇతి బీజం. గుణభృన్నిర్గుణో మహాన్ ఇతి శక్తిః. సంసారతారకో రామ ఇతి మంత్రః. సచ్చిదానంద విగ్రహ ఇతి కీలకం. అక్షయః పురుషః సాక్షీతి కవచం. అజేయః సర్వభూతానాం ఇతి అస్త్రం. రాజీవలోచనః శ్రీమాన్ ఇతి ధ్యానం. శ్రీరామ ప్రీత్యర్థే దివ్య సహస్రనామ జపే వినియోగః. ధ్యానం. శ్రీరాఘవం దశరథాత్మజమప్రమేయం సీతాపతిం రఘుకులాన్వయరత్నదీపం ఆజానుబాహుం అరవిందదలాయతాక్షం రామం నిశాచర వినాశకరం నమామి. నీలాంబుజశ్యామలకోమలాంగం సీతా సమారోపిత వామభాగం పాణౌ మహాసాయకచారుశాపం నమామి రామం రఘువంశనాథం. లోకాభిరామం రణరంగధీరం రాజీవనేత్రం రఘువంశనాథం కారుణ్యరూపం కరుణాకరంతం శ్రీరామచంద్రం శరణం ప్రపద్యే. ధ్యాయేత్ ఆజానుబాహుం ధృతశరధనుషం బద్ధ పద్మాసనస్థం పీతం వాసోవసానం నవకలదళస్ఫర్ధినేత్రం ప్రసన్నం వామాం కారూఢ సీతాముఖకమలమిలలోచనం నీరదాభం నానాలంకారదీప్తం దదతమురుజటామండలం రామచంద్రం. నీలాంబోదరకాంతికాంతమనుషం వీరాసనాధ్యాసినం ముద్రాం జ్ఞానమయీం దధానమపరం హస్తాంబుజం జానుని. సీతాం పార్శ్వగతాం సరోరుహగతాం విద్యుమ్నిభాం రాఘవం పశ్యంతి ముకుటాంగదాది వివిధ కల్పోజ్వలాంగం భజే. స్తోత్రం. రాజీవలోచన శ్రీమాన్ శ్రీరామో రఘుపుంగవః రామభద్రః సదాచారో రాజేంద్రో జానకీపతిః అగ్రగణ్యో వరేణ్యశ్చ వరదః పరమేశ్వరః జనార్దనో జితామిత్రః పరార్థైకప్రయోజనః విశ్వామిత్రప్రియో దాంతః శత్రుజిత్శత్రుతాపనః సర్వజ్ఞః సర్వదేవాదిః శరణ్యో వాలిమర్దనః ఘ్రాణభావ్యో పరిచ్ఛేద్యో వాగ్మీ సత్యవ్రతః శుచిః జ్ఞానగమ్యో దృఢప్రజ్ఞః కరధ్వంసీ ప్రతాపవాన్ ద్యుతిమాన్ ఆత్మవాన్ వీరో జితక్రోధోరిమర్దనః విశ్వరూపో విశాలాక్ష ప్రభుః పరివృఢోదృఢః ఈశః ఖడ్గధరః శ్రీమాన్ కౌసలేయోనసూయకః విపులాంసో మహారస్కః పరమేష్ఠీపరాయణः సత్యవ్రతः సత్యసంధో గురుః పరమధార్మికः లోకజ్ఞో లోకవందశ్చ లోకాత్మా లోకకృత్పరः అనాదిర్భగవాన్ సేవ్యో జితమాయో రఘూద్వహः రామో దయాకరో దక్షః సర్వజ్ఞః సర్వపావనः బ్రహ్మణ్యో నీతిమాన్ గోప్తా సర్వదేవమయో హరిః సుందరః పీతవాసాశ్చ సూత్రకారః పురాతనः సౌమ్యో మహర్షిః కోదండీ సర్వజ్ఞః సర్వకోవిదः కలిః సుగ్రీవవరదः సర్వపుణ్యాదికప్రదः భవ్యో జితారిషడ్వర్గో మహోదారో ఘనాసనः సుకీర్తిరాదిః పురుషः కాంతః పుణ్యకృతాగమः అకల్మషశ్చతుర్బాహుः సర్వావాసో దురాసదः స్మితభాషీ నివృత్తాత్మా స్మృతివాన్ వీర్యవాన్ ప్రభుః ధీరో దాంతో ఘనశ్యామः సర్వాయుధ విశారదः
आध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयः सूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वह्नि शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः पूर्णपुरःपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागस्तपस्वी सोजनेश्वरः कल्याणप्रकृतिकल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वधृत् नित्यो नियतकल्याणः सीताशोकविनाशकृत् काकुत्सपुण्डरीकाक्षो विश्वामित्रभयापहः मारीचमदनो रामो विराधवधपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञसत्यवादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रः शत्रुघ्नः केशवस्ताणुरीश्वरः भूतादिः शम्भुरादित्यस्तविष्टः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमृच्छुर्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विक्ष्वक्सेनो महातपः लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्रवूर्जितप्रांशुरुपेन्द्रो वामनो बली धनुर्वेदो विधाता च ब्रह्मविष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यप्रकटप्रीतिवर्धनः सम्भवो अतीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभुः मदनो मदनो व्यापी विश्वरूपो निरञ्जनः नारायणो अग्रणी साधुर्जटायुप्रीतिवर्धनः नैकरूपो जगन्नाथः सूरकार्यहितस्वभूः जितक्रोधो जितारातिः प्लवगादिपराज्यदः वसुधः सुभुजो नैकमायो भव्यप्रमोदनः चण्डासुसिद्धिदः कल्पः शरणागतवत्सलः अगधो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृक् वसिष्ठो ग्रामणी श्रीमान् अनुकूलप्रियं वदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्ताटकान्तकः वैकुण्ठप्राणिनां प्राणः कमटः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपीगोपालसंवृतः मायावी व्यापको व्यापी रैणुकेयबलापहः पिनाकमधुनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरताग्रजः
श्रीधरः सद्गतिर्लोकसाक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णपुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोधरो धराधारश्चतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भः शेषसायी क्षीराब्धिनिलयो मलः आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भो निवृत्तविषयस्पृहः त्रिकालग्नो मुनिः साक्षी विहाय सगतिकृती पर्जन्यः कुमुदो भूता वासः कमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्तकृत् दिव्यायुधधरः श्रीमान् अप्रमेयो जितेन्द्रियः भूदेववन्द्यो जनकप्रियकृत् प्रपितामहः उत्तमः सात्विकः सच्चसन्धस्त्रिविक्रमः सुव्रतः सुलभः सूक्ष्मः सुघोषः सुखदः सुधीः दामोदरोच्युतः सार्गी वामनो मधुराधिपः देवकीनन्दनः सौरी सूरः कैटभमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सरऋतुपक्षो ह्ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखादिगो विद्याराशिः परमगोचरः शेषो विशेषो विगतकल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वर्णो वण्यगुणोज्ज्वलः कर्मसाक्षमरश्रेष्ठो देवदेवः सुखप्रदः देवादिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्री सार्गपाणी रघुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिपुरुषोऽव्ययः अहल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयी श्रीमन्नयो नगधरो ध्रुवः लक्ष्मी विश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः वाणारीमर्दनो यज्वानुत्तमो मुनिसेवितः देवाग्रणी शिवध्यानतत्परः परमः परः सामगेयप्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यपुण्यादिकपूर्वः पूर्णः पूरयितारविः जटिलः कल्मषध्वान्तप्रभञ्जनविभावसुः अव्यक्तलक्षणो व्यक्तो दशाश्वद्वीपकेसरी कलानिधिकलानादो कमलानन्दवर्धनः जयी जितारिः सर्वादिः शमनो भवभञ्जनः अलङ्करिष्णुरचलो रोजिष्णुर्विक्रमोत्तमः आसुः शब्दपतिः शब्दगोचरो रञ्जनो रघुः निःशब्दप्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वसहस्रपात् सनातनतमस्रग्वीपेशलोजविनाम्बरः शक्तिमान् शङ्खभृन्नादः गदापद्मरथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वीतसाध्वसः शताननः सहस्राक्षः शतमूर्तिर्घनप्रभः हृतुः पुण्डरीकशयनः कठिनो द्रवयेव च उग्रो ग्रहपतिः श्रीमान् समर्थोनद्धनासनः अधर्मशत्रुरक्षोघ्नः पुरुहूत पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणश्यामः कपर्दी नीललोहितः रुद्रः पशुपतिस्ताणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिस्वा विरिञ्चो विष्टरस्रवाः
अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षकलाधरः निदागस्तपनो मोघः श्लक्षणः परबलापहृत् कबन्धमदनो दिव्यः कम्बुग्रीवः शिवप्रियः शङ्खो निलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोतिथिः सूरप्रमाधीपापनाशकृत् वसुश्रवा कव्यवाहः प्रतत्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः पवित्रपादः पापारिर्मणिपूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्दर्शो दुस्सहो भयः अमृतेशो अमृतवपुर्धर्मी धर्मकृपाकरः भर्गो विवस्वान आदित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमाली नागेशस्वाधिष्ठानषडाश्रयः चतुर्वर्गफलो वर्णी शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्तकालज्ञानी महावटुः परार्धवृत्तिरचलो विविक्तश्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रकर्णं कर्म कर्मकृत्कर्म यथोक्षजः ध्येयो धुर्योधराधीशः सङ्कल्पः सर्वरीपतिः परमार्धगुरुर्वृद्धः शुचिराश्रितवत्सलः विष्णुर्विष्णुर्विभुर्वन्द्यो यज्ञेशो यज्ञपालकः प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकभावनः केशवः केशिहा काव्यः कविः कारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विक्ष्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वक्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो धाता दामोदरप्रभुः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशप्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियो अच्युतः सत्यः सत्यकीर्तिर्धृतिस्मृतिः कारुण्यं करुणो व्यासः पापहासान्तिवर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः बदरीनिलयः शान्तस्तपस्वी वैद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः श्रियःपतिः तपोवासो मुदावासः सत्यवास्यः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणज्ञः पुण्यदः पुण्यवर्धनः शङ्की चक्री गदी सार्गी लाङ्गली मुसलीहली किरीटी कुण्डली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजित् शत्रुतापनः शास्ता शास्त्रकरः शास्त्रः शङ्करः शङ्करस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः पवनः संहतः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् सर्वदा कामदः श्रीदा कीर्तिदो अकीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेश प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृद्धेवः सर्वलोकसुखावहः अक्षय्यः शाश्वतोऽनन्तः क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः
सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योमितभाषणः आजानुबाहुः सुमुखः सिंहस्कन्दो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजासुदीप्तमान् कालात्मा भगवान् कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वसृड्विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतः सुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वश्रीमान् आश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्तस्तमसश्चेत्ता नारायणः परः अनादिनिधनः स्रष्टा प्रजापतिपतिर्हरिः नरसिंहो हृषीकेशः सर्वात्मा सर्वदृग्वसी जगतस्तस्तुषश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वदृग्व्ययः पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योतिः परन्धाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतस्ताणुरुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभुरुद्विभुः रामः श्रीमान् महाविष्णुर्विष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारवाच्यो भगवान् श्रीर्भूलीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधिः शरण्यः सर्वदेहिनां श्रीमन्नारायणस्वामी जगतां पतिरीश्वरः श्रीसशरण्यो भूतानां संश्रिताभीष्टदायकः अनन्तश्रीपति रामो गुणभृन्निर्गुणो महान् इति श्री आनन्दरामायणे वाल्मीकीये श्रीरामसहस्रनामस्तोत्रम् शुभं भवतु सर्वे जनाः सुखिनो भवन्तु श्रीरामार्पणमस्तु।